श्री श्रीराजराजेश्वरि षोडशि नौमि ह्रीञ्जपमात्रतुष्टहृदयाम् श्रीचक्रराजालयाम् भाग्यायत्तनिजाङ्घ्रिपङ्कजनतिस्तोत्रादिसंसेवनाम् स्कन्दे निधिम् लावण्यपाथोनिधिम् त्राणपरायणाम् भगवतीम् श्रीराजराजेश्वरीम् नौमि ह्रीमत आदधातिसुगिरा वागीश्वरादीन्सुराम् लक्ष्मीन्द्रप्रमुखांश्च सत्वरमहो यत्पादनम् रेजन कामादींश्च वशीकरोति तरसायासं विना मुदा भक्तप्राणपरायणाम् भगवतीं श्रीराजराजेश्वरीं नौमि श्रीसुतजीवनप्रदकटाक्षाम् शाम् शशाङ्कम् रविम् कुर्वाणाम् निजकर्णभूषणपदा दानेन तेजस्विनौ शाम्पेयम् निजनासिका सदृशता दानात् तथा भक्तत्राणपरायणम् भगवतीम् श्रीराजराजेश्वरीम् नौमि श्रीविधिभामिनी करलसत्संचामराभ्यां मुदा सव्ये दक्षिणके च वीजनवती मैन्द्रात्तसत्पादुकाम् वेद्यैरात् तव पुर्भिराधरभरात्संस्तूयमानाम् सदा भक्तत्राणपरायणाम् भगवतीम् श्रीराजराजेश्वरीम् नौमि श्रीमतिधैर्यवीर्यजननीम् पादाम्बुजे जातु चिन्नम्राणामपीम् शान्ति विश्राणयन्तीं जवात् श्रीकामेशमनोऽम्बुजस्य दिवसे शानार्भकाणाम् ततिम् भक्तत्राणपरायणाम् भगवतीम् श्रीराजराजेश्वरीम् नौमि श्रीपतिपद्मयोनिगिरिजानाथैर्समाराधिताम् रम्भास्तम्बसमानसक्तियुगलाम् कुम्भाभिरामस्तनीम् भामिन्यादिविशोपमेयविषयोष्वत्यन्तवैराग्यदाम् भक्तणपरायणाम् भगवतीम् श्रीराजराजेश्वरीम् नौमि व्याहृतिनिर्जिता मधुरनी गर्वा भवत्यञ्जसा मूका अप्यवशाव्यधङ्घ्रियुगली सन्दर्शनाज्जातु चेत् हार्दाध्वान्तनिवारणम् विदधतीम् कान्त्यानखानाम् हिताम् भक्तत्राणपरायणाम् भगवतीम् श्रीराजराजेश्वरीम् नौमी ब्रह्मविभोधिनीम् नमुचि जिन्मुख्यामराणाम् ततेर्भण्डाव्याशरखण्डनैकनिपुणाम् कल्याणशैलालयाम् फुल्लेन्दीवरगर्वहारिनयनाम् मल्लीसुमालङ्कृताम् भक्तप्राणपरायणाम् भगवतीम् श्रीराजराजेश्वरीम् नौमि प्रीतिमतां यदङ्घ्रियुगलार्चायाम् न बन्धो भवेत्साक्षेन्द्विद्यनगः चिरमहो नाथे नदीनामिति मूकः प्राह महाकविर्हि करुणा पात्रम् भवान्यास्तुतिम् तत्राणपरायणाम् भगवतीम् श्रीराजराजेश्वरी नौमी प्राप्तिकृते यदीयपदयोर्विप्राः समस्ते शणास्यक्त्वा सद्गुरुमभ्युपेत्य निगमान्तार्थम् तदास्यां श्रुत्वा तम् प्रविचिन्त्ययुक्तम् सादरं। राजे नौमी ताम् निरोध सज्जन भगवतीम् श्रीराजराजेश्वरीम् नौमि प्राणनिरोधसज्जनसमासङ्गात्मविद्यार्मुखै आचार्याननपङ्कजप्रगळितैश्चोतो विजित्याश्रुयाम् आधारादिसरोरुहेषु सुखतो ध्यायन्ति ताम् सर्वदा भक्तत्राणपरायणाम् भगवतीम् श्रीराजराजेश्वरीम् नौमी न्यायमुखेषु शास्त्रनिवशेष्वत्यन्तपाण्डित्यदाम् वेदान्तेष्वपि निश्चलामलधियम् संसारबन्धापहाम् दास्यन्तीम् दयया प्रणम् रवितते कामारिवामाङ्कगाम् भक्तप्राणपरायणाम् भगवतीम् श्रीराजराजेश्वरीम् नौमि त्वाम् शुचिसूर्यचन्द्रनयनाम् ब्रह्माम्बुजाक्षा गजेड्रूपाणि प्रतिगृह्य सर्वजगतां रक्षाम् मुदा सर्वदा कुर्वन्तीम् गिरिसार्वभौमतनयाम् क्षिप्रम् प्रणम्रेष्टदाम् भक्तत्राणपरायणां भगवतीम् श्रीराजराजेश्वरीम् नौमि त्वाम् शरदिन्दुसोदरमुखीम् देहप्रभा निर्जितप्रोद्यद्वासरनाथसन्ततिमघाम्भोराशिकुम्भोद्भवम् पञ्चप्रेतमये सदास्तिमतीम् दिव्ये मृगेन्द्रासने भक्तत्राणपरायणां भगवतीम् श्रीराजराजेश्वरीम् नौमि त्वामनः पेक्षकारणकृपेति कीर्तिम् गताम् नौकाम् संसृतिनीरधेस्तु सुदृढाम् प्रज्ञानमात्रात्मिकाम् कालाम्भोधसमानकेशनिचयाम् कालाहितप्रेयसीम् भक्तप्राणपरायणाम् भगवतीम् श्रीराजराजेश्वरीम् नौमि त्वाम् गणपः शिवो हरिरुमेत्याद्वैर्वचोभिर्जनास्तत्तन्मूर्तिरता वदन्ति परमप्रेम्णा जगत्यान्तुयाम् ताम् सर्वाशयसंस्थिताम् सकलदाम् कारुण्यवारान्निधिम् भक्तणपरायणाम् भगवतीं श्रीराजराजेश्वरी इति श्रृङ्गेरी श्रीजगद्गुरुश्रीसच्चिदानन्दशिवाभिनवनृसिंहभारतीस्वामिभिः विरचित षोडशी